संस्कृत भारत्याः संस्कृत रील योजनानुसारं पद्यमेकं प्रस्तौमि। उपकर्तुं यथा स्वल्पः समर्थो न तथा महान् प्रायः कूपः तृषां हन्ति सततं न तु वारिधिः। यदा तृषा अस्ति पिपासा अस्ति तदा कूपः एव ताम निवारयति न तु समुद्रः। यद्यपि वारिधिः नाम समुद्रः महान् अस्ति तथापि कूपः इव तृषां निवारयितुं न समर्थः। एवमेव रील यद्यपि अल्पकालकं क्षणशः कणशश्चैव अस्माकं उपयोगाय कल्पते एव। धन्यवादः।